अथ दशमोऽध्यायः। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंवितम् अन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपदुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैका दुष्टमय्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रङ्खालयम् तस्या देव्यास्तनौ जग्मुरैवासीत्तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् शरवर्षैश्च्युतैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका दैत्येन्द्रस्तत्प्रतीघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी। बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततश्चरशतैर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथाददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमते अभ्यधावत तां देवीं दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्च्युतैर्बाणैश्चर्मचार्ककरामलम्